सुनल जाए आज नरक निवारण चतुर्दशी अछि और नरक निवारण चतुर्दशी के कथा सुनल जाए। पार्वत्युवाच कथं यं पुरं मार्गं त्यक्त्वा दैवं व्रजे नरः एतन्मे महादाश्चर्यं प्रत्यक्षं कुरु शंकर। शंकरवाच शृणु देवी यथावृतं कथां पौराणिकीं शुभां जमसप्तनहन्त्रीं च शिवशासनदायिकां। कश्चिद् आसीद् पुराणिकादस्त्वामिख प्रियः प्रत्यन्तदेशवासी च भूधरा सन्निकेतनम् सीमान्ते च सदा तिष्ठेत् कुटुम्बपरिपालकः। तन्वापि नो धनुर्धारी श्यामांगः कृष्णकञ्जुकः बद्धगोधाङ्गुलित्राणः सदैव मृगयारतः। एवं विधो निखादोऽसौ चतुर्दश्यां दिने शुभे व्यवहाराकैश्च द्रव्यार्थे देवागारे प्ररुन्धति। तेनापि देवता दृष्टा जनानां वचनं श्रुतम् उपवासव्रतानां च शिवः शिव शिवेति च दीनां ते तैस्तदा मुक्ता प्राप्तर्द्रव्यं प्रदीयताम्। ततोऽसौ धनुरादाय दक्षिणेन गतः स्वयम् आगच्छन् स वनोददेशे जनः संचकारशः शिव शिव स्व किमेदन् किमत्ते शिव शिव स्व किमत्ते त्वं कुर्वन्ति नगरे जनाः वने चरानिरीक्षंस्तु चतुर्दिक्षु इतस्ततः पदं च पदमार्गं च आश्रमे सुकरान् मृगान् वनं पर्वतं सर्वं भ्रमं तद्दिनं गतं सम्प्राप्तं तेन नो किञ्चित् मृगशूकरतित्तिरिं निराशो लुब्धको जातस्तदा चास्तङ्गतो रविः चिन्तित्वा जलोपां ते जागरं जीवघातनं संविदस्याम्यहं रात्रौ निश्चितं मम जीवनं गतौसो जलसामापिप्य तिरस्तौ जालिमध्यतः ऊटजं कर्तुमारेभे आत्मनो गुप्तिकारणात् जालिमध्ये महालिङ्गमस्ति स्वायम्भुवं शुभं बिल्ववृक्षो महादिव्यो जालिमध्येन संस्थितः गृत्वा तस्य पत्राणि मार्गशुद्ध्यर्थमाक्षिपत् क्षिप्तानि दक्षिणे भागे गतानि लिङ्गमूर्ध्वनि न दिवा भोजनं तस्य आमिखे लुब्धमानसः ततश्च चिन्तयामानस्य न निद्रा समजायत जस्य गन्धं समासाद्य लुब्धकस्य वरानने न तिष्ठन्ति मृगाः सर्वे सरघात भयात् तदा मृगान् निरीक्षतस्य निद्रा नाशोऽप्यजायत बिल्वजालिङ्गतस्तस्यास्य प्रथमः प्रहरो गतः ततो जलार्थमायात हरिणी गर्भसंयुता यौवनस्था स्वरूपा च स्तनपीना सुशोभना निरीक्षंसि दिशः सर्वा वृषमुत्फुल्ललोचना लुब्धकेनापि सा दृष्ट्वा बाणलक्ष्यं समागता बाणश्च सन्दिस्तस्तेन एकदृष्टेन चेतसा त्रोटित्वा च पत्राणि प्रक्षिप्तानि शिवोपरि शिवं देवं सदा ध्यायन् शीतेन परिपीडितः एतस्मिन्तरे दृष्टो हरिण्या लब्धकस्तथा लुब्धकस्तु स्वरूपेण कृतान्तिव तिष्ठति दृष्ट्वा तु तस्य संधानं जं दष्टा सम्प्रभं सा मृगी दिव्यया वाचा लुब्धकं वाक्यं ब्रवीत् स्थिरो भव महाव्याधः सर्वजीवकृन्तत किमर्थं हन्तुमुद्युक्तः कथयस्व मम प्रभो व्याधवाच कुटुम्बं पीडितं मे अद्य क्षुधया च मया सह धनं च मद्गृहे नास्ति तेन त्वां हन्मि शोभने सूतवाच जातपूजा प्रभावेन जागरोपोखनेन च चतुर्धांसेन पापानां विमुक्तो लुब्धकस्तथा लुब्धकस्तु ततो दृष्ट्वा मृगिं मानुकभाखिनीम् आश्चर्यं परमं दृष्ट्वा किमश्चर्धर्मसमन्वितः व्याधवाच मया हि पातिता जीवा उत्तमा अधम मध्यमा न श्रुतां ईदृशी वाणी स्वापदानां कदाचन कस्मिन् देशे त्वम् उत्पन्ना कस्मात् स्नादिगाहता कतस्व प्रयत्नेन परं कौतूहलं हि मे मृग्युवाच
शृणुत्वं लुब्धश्रेष्ठ कथयामि तवाखिलम् आसनं पूर्वं मदारभ्य स्वर्गे शक्रस्य चाप्सरा अनन्तरूपलावण्या सौभाग्येन विगर्विता सौभाग्यमदपुष्टाङ्गो दानवो मदगर्विता मयि सकृतो भर्ता हिरण्याक्षो महासुरः तेन सार्धं मया भुक्तं चिरकालं यथेप्सितम् अन्यस्मिन् दिवसे व्याधः क्रीडन्त्या मे सुरेण च प्रत्यहं प्रेक्षते नित्यं शङ्करस्याग्रतस्तथा यावद् गच्छाम्यहं तत्र तावन्मा शङ्करो ब्रवीत् क्वा गत्वा त्वां वरारोहे गेन वा सङ्गता शुभे किं वा सौभाग्यम् अर्घेन नायता मम मन्दिरं सत्यं कथय शीघ्रत्वं नो वा शापं ददामि ते शापभीत्या मया तत्र इत्युक्तं शङ्कराग्रतः शृणु देवि प्रवक्ष्यामि शापानुग्रहकारकः ममास्ति भर्ता विश्वेषु दानवेन्द्रो महाबलः तेन सार्धं मया देव क्रीडितं द्विजमन्दिरे तेनाहं नागता शीघ्रं सृष्टिसंहारकारक रुद्रस्तवचनं श्रुत्वा सकोपो वाक्यं ब्रवीत् मृगः कामातुरो नित्यं हिरण्याक्षो भविष्यति त्वं मृगी तस्य भार्या वै भविष्यसि न संशयः त्यक्त्वा स्वर्गं तथा देवान् दानवं भोक्तुमिच्छसि द्वादश अवदानि भो भद्रे भविता शाप एव ते परस्परस्य शोकेन शापां तोऽपि भविष्यति अनुग्रह पुनस्त्वेक शङ्करेण कृतः स्वयं कदाचिद् व्याधप्रबलस्तद् वा तद्वसान्निध्यमाश्रितः बलार्धं तद् सब प्राप्तः पूर्वजन्म स्मरिष्यसि अत ऊर्ध्व तदा रुद्रं दृष्ट्वा मोक्षमाप्स्यसि शङ्करो न मया दृष्टो वत्सस्य समेन महावने ततो दुःखमनुप्राप्ता मांसमेध विवर्जिता गर्भाक्रान्ता विशेषेण न बध्या चेत् निश्चितमं तत्कुटुम्बस्य ते नूनं भोजनं न भविष्यति आयास्यति मृगी त्वन्या मार्गेणानेन लुब्धक पीना यौवन संपन्ना बहुमांसा मदुद्धता भोजनं सुकुटुम्बस्य तब सद्यो भविष्यति अथान्यो मृगो व्याधा पानार्धं तु जलाशये आगमिष्यन्ति प्रत्युखे क्षुधा तस्य न संशयः गर्भं त्यक्त्वा पुनः प्रातः बालान् सन्दिश्य बन्धुः सपदैरागमिष्यामि सन्दिश्य च सखी जनं तस्याद् वचनं श्रुत्वा व्याधो विस्मयमागतः क्षणमेकं तथा स्थित्वा व्याधो वचनं ब्रवीत् नागमिष्यन्ति चेदन्यो जीवत्वमपि गच्छसि क्षुधया पीडितोऽहं वै कुटुम्बश्च विशेषतः प्रातस्त्वया मम गृहमागन्तव्यं यथा तथं शपथं च व्रतं व्रजत्वं हि यथा मे प्रत्यो भवेत् पृथ्वी वायुरादित्या सत्ये तिष्ठन्ति देवता तस्मात् सत्येन गन्तव्यं भवत्या स्वगृहं प्रति तस्य तद्वचनं श्रुत्वा गर्भार्ता सा मृगी तदा चक्रे सत्यप्रतिज्ञां वै व्याघ्रस्याग्रे पुनः पुनः मृग्युवाच द्विजो भूत्वा तुजो व्याघ्र वेदभ्रष्टो अभिजायते स्वाध्यायाः संध्याया रहितः सत्य शौच विवर्जितः अविक्रियाणां विक्रेता अपूज्यानां तु च याचकः तस्य पापेन लिप्यामि यद्यहं नागमे पुनः दुष्टबुद्धौ तौ जतपापं धूर्ते वा ग्रामकण्टके नास्तिके च विशीले च परदारणते तथा वेद विक्रयिने चैव सबसूतक भोजने मृतसज्जा प्रतिग्राहे माता पित्रोडपालके दानं दातुं प्रवृत्तस्य जो अनन्तराय करो नरः तस्य पापेन लिप्यामि यद्यहं नागमे पुनः देवद्रव्यं गुरुद्रव्यं ब्रह्मद्रव्यं हरे तुजः तस्य पापेन लिप्सामि यद्यहं नागमे पुनः दीपं दीपेन जः कुर्यात् पादं पादेन धावयेत् तस्य पापेन भर्तारं स्वामिनं मित्रमात्मनं बलमेव च गां विप्रं गुरुं नारीं जो मार्यति दुर्मने अवैष्णव च जतपापं दाभिके जने अचिन्देन्द्रिये धूर्ते च परदादोषानुकीर्तने कीर्तने च कतर्जे च परदारणते तथा सदाचारविहीने च परपीडा प्रदायके परपैशून्ययुक्ते च कन्या विक्रयकारके पारापवाद संदुष्टे सर्वधर्म विवर्जिते
बिखली पतो बार्दुघो पित्रो अनंतरदायके हेतुके बकवृत्तौ च कुटसक्षे प्रदे तथा एते खांग पातकं मस्जं यदि नायामि ते गृहं जतपापं ब्रह्महत्यायां पितृमातृवधे यथा यथे विधा तस्य पापेन लिप्स्यामि जदहं नागमे पुनः जत पापं लुब्धकानां च जत पापं गर्दायिनां तेन पापेन न लिप्यामि जदहं नागमे पुनः द्विभार्जः पुरुषो यस्तु समदृष्ट्या न पश्यति तेन पापेन लिप्यामि जदहं नागमे पुनः सदकृत दत्वा तुजः कन्यां द्वितीयाया प्रयक्षते तस्य पापेन लिप्यामि जद्यहं नागमे पुनः कथायां कथ्यमानायानन्तरं कुरुते नरः तेन पापेन लिप्यामि जद्यहं नागमे पुनः पतिनिन्दापरो नित्यो वेदनिन्दापरो हि यः तेन पापेन लिप्यामि जद्यहं नागमे पुनः दस्य संग्रहणी भार्जा ब्राह्मणी च विशेषतः तस्य पापेन लिप्यामि जद्यहं नागमे पुनः प्रेत साधेतु जो भुक्ते पतिते बहुयाजके शास्त्रार्थ नृत्य पुराणार्थ विवर्जिते मूर्खे पाखंड नृत्य क्रिये विक्रय द्विजे एते खांग पातकं मस्जं यदि नायामि ते गृहं एकाको मिष्टं स्नाति भार्जा पुत्र विवर्जितः आत्मजां गुण संपानां समान सदृशे वरे न प्रयक्षते स कन्यां नरो भाग्यान् दुर्लभः तस्य पापेन लिप्यामि जद्यहं नागमे पुनः मृगे वाक्यं ततः श्रुत्वा लुब्धको हृष्टमानसः संहृत्य च बाणसन्धानं मुमोच हरिणीं सदा तस्या मुक्तिप्रभावेन लिङ्गस्यापि प्रपूजनात् तस्मिन्नेव क्षणे जाते अपरा प्राप्ता मृगी तदा संत्रस्ता भयं समङ्गना पतिम् अन्वेक्षति मुहुः जालिमध्ये स्थिते नाथ दृष्टा सा लुब्धकेन तु पुनर्वृक्षस्य पत्राणि त्रोटयित्वा करेण तु क्षिप्तानि दक्षिणे भागे लिङ्गोपरि दीक्षया तस्या बदार्धे तेनाथ बाणो धनुकि सन्धितः तिष्ठंस्तत्रैकचित्तेन कुटुम्बार्थं जिज्ञासया दृक्ष्य लुब्धको यावद् बाणां तस्यां विमुच्यति तावन् मृगया स सन्दिष्टो दृष्ट्वा तं विहुलाभवत् सद्येव भगिनीमेऽपि लुब्धकेन विनाशिता मम किं जीवितव्येन तस्या दुःखेन पीडिता वरं मृत्युर्न शोको वै दृष्ट्वा व्याधं विशेषतः एवं संचेत हरिणी लुब्धकं वाक्यं ब्रवीत धनुर्धर बर व्याघ जवनिं कृतंत रेहि मे वचनं चैक पश्चात् त्वं मा निपातय आयाता हरिणी चैका मार्गे नानेन लुब्धक समायाता तवा नैवं सत्यं कथय सुब्रत चक्षुत्वा लुब्धकं तत्र विस्मृतेक्षेण एकत तस्यास्तु जादृशी वाणी अस्याश्चैव तु तादृशी सा चैखा जागता नूनं प्रतीक्षा पालनाय च अथवान्या समायाति तया या कथिता पुरा लुब्धग्वाच अहोरात्रं कृतं कष्टं कुटुमार्धे मया मृगी अधुना त्वां हनिष्यामि देवानां स्मरणं कुरु व्याधोक्तवचनं श्रुत्वा हरिणी दुःखिता भृत्यं व्याधं प्राहरुदिता भैभो मां व्याध निपातय तेजोबलं तथा सर्वं निर्दग्धं विरह अग्निना अहं प्राणान् प्रमुक्ष्यामि भोजनं ते न जायते बलवांश्च महातेजो मदमांस समन्वितः अन्यश्चापि न गौरांगो मृगो गमिष्यति अहं च दुर्बला नूनं मेदमांस विवर्जिता केवलं पापभाकत्वं मम प्राण विमोचकः मार्गे नानेन भो व्याध आगमिष्यति संस्फुटं तं हत्वा तव भो व्याध तृप्तिर्नूनं भविष्यति तथोक्तं लुब्धकं श्रुत्वा किं करोमीति चिन्त्य च मृगीप्राह संयुक्तार्थ मेघ मे निश्चयो हृदयि संचित लुब्धकः प्राह मृगिं शोकातुरं शिकृषां सत्यं वद महाभागे प्रत्योजे मे यथा भवेत्
तस्य तद्वचनं श्रुत्वा हरिणीं दुःखकर्षिता चक्रे सत्यप्रतिज्ञां तु व्याधस्याग्रे पुनः पुनः। मृग्युवाच क्षत्रियस्य रणं श्रुत्वा संग्रामे जो न गच्छति तस्या पापेन लिप्यामि जद्यां नागमे पुनः। भेदयन्ति तडागानि वापिनां च गवामपि मार्गस्थानं च ये दन्ति सर्वसत्त्वभयङ्करा। ते खाङ् पातकं मश्चं यदि नायामि ते गृहम् एतिक्षुत्वा तु व्याधेन सापि मुक्त्वा मृगी तथा। जलं पीत्वा तु बहुशो गत्वा सद्यो यथागतं जालिमध्ये स्थितस्यापि द्वितीयः प्रहरो गता। त्रिटित्वा बिल्वपत्राणि पुनरदेव नियोजयेत् पीडितादेव सुईतेन क्षुधयाग्रे चिन्तया। शिवः शिवेति जल्पन्न वै न निद्रामुपलब्धवान् कृतं सुरार्चन तेन प्रहरे प्रहरे गते। भिक्षंश्चैव दिशः सर्वा सत्त्वमार्गान् निरीक्षेत् लुब्धकेनाथ दृष्टोऽसौ हरिणः स्फुरते क्षणः विलोकयन् दिशः सर्वा मार्गमाणो मृगीपदान्। सौभाग्यबलदर्पाढ्यो मदनान्मत्तपीवरः तं दृष्ट्वा बाणमुद्यम्य आकरणं तुष्टचेतसा बाणं मुञ्चते तावद् वै यावद् दृष्टो मृगेन तु कालरूपं तु तं दृष्ट्वा मृगश्चिन्तवान् भृशं निश्चयो भविता मृत्युर्गोचरो अस्य गतो यतः भार्या प्राणशमा मे अद्य व्याधेन निपातिता तया विरहितस्याद नूनं मृत्युर्भविष्यति। हाहाकालकृतात् पापाद्यद् भार्यात् दुःखमागतं भार्यायाः न समं सौख्यं गृहमेऽपि च वनेऽपि च तस्य विना न धर्मो अस्ति नार्थकामो विशेषतः। वृक्षमूले अपि दयिता यत्र तिष्ठति तद्गृहं प्रसादो अपि तया हीनः कान्ताराधयिष्यते। धर्मकामार्थकार्येषु भार्या पुंसः सहायिनी विदेशेन गतेनापि सा वै विश्वासकारिणी। नास्ति भार्या समो बन्धुर्नास्ति भार्या समं सुखं नास्ति भार्या समं लोके नरस्यार्थस्य भेकजम्। जस्य भार्या गृहे नास्ति सापि च प्रियबाधिनी। अरण्यं तेन गन्तव्यं यथारण्यं तथा गृहम् एका प्राणसमा मे भूत् द्वितीया प्राणदा मम। इत्येवं चिन्तित्वा तु लुब्धकं वाक्यमब्रवीत्। मृगवाच शृणु व्याध नरश्रेष्ठ आमेखाहार भोजनं जत्ते पृच्छाम्यहं वीर तद्व्यक्तं वद मे प्रभो। आगतं हरिणी युग्मं केन मार्गेण तद्गतं त्वया विनाशितं वाद्य सत्यं कथय मेऽधुना। तस्य तद्वचनं श्रुत्वा लुब्धको विस्मयं गतः असावापि न सामान्यो देवता काप्युन्नुत्तमा। उवाच लुब्धकः सद्धि तस्याग्रे वाक्यमुत्तमं ते गतेनेन मार्गेण शपथं कृत्वा ममागृतः ताभ्यां दतोऽसि भुक्तर्थे त्वम् अधुना यतः सम्प्रति त्वां हनिष्यामि नैव मोक्षं कहिर्चित्। मृगवाच तत्सत्यं कीदृशः ताभ्यां वाक्यमुक्तं तवागृतः येन ते प्रत्ययो जातो मुक्तो तद्धरणीद्वयं ते गते केन मार्गेण जे मुक्ते व्यागतेऽधुना। व्याधवाच ते गतेनेन मार्गेण स्वमाश्रम पदङ्गयो व्याधेन गतास्ताम्यां सपता मे कृता सदा। मृगवाच ताभ्यां व्याध्यदुक्तं तत्करोति च चान्यथा प्रभाते त्वद्गृहं नूनम् आगमिष्यामि निश्चितमं। भार्या ऋतुमती मे अद्य कामार्ताप्यधुना वृषं मत्वा गृहेषु भुक्त्वा तामापृच्छत च सुहृज्जनान्। सर्वदरागमिष्यामि गृहं मे नात्र संशयः मध्येऽहं स्वगृहं नाद्य नेतु शक्तः कथञ्चन तद्वृथा मरणं मे स्यादति त्वं चातिर्धातत। लुब्धगवाच असत्यं भाससे धूर्त प्रतार्यसि मां भृतां ज्ञात्वा मृत्युं स्थितं तत्र तदा गच्छति कोऽल्पधि। व्याधस्य वचनं श्रुत्वा हरिणो वाक्यमब्रवीत् शपथैरागमिष्यामि यथा ते प्रत्ययो भवेत्। व्याधवाच मृगत्वं शपथान् ब्रूहि विश्वासो मे भवेत् तथा यदा हि प्रेक्ष्याम्यसि त्वां स्वगृहं प्रतिकामकम्। मृगवाच भर्तारं वञ्चेते रा स्त्री स्वामिनं वञ्चते नरः मित्रं च वञ्चतेरस्तु गुरुद्रोहं करोति जः। विरसं तु रसं दद्यात् प्रेम भेदं करोति जः। भेद जेद स तडागानि प्रसादं पाति तुजः
प्रभातशीलौ जो विप्रः क्रय विक्रयकारकः संध्या स्नान विहीनश्च वेदशास्त्र विवर्जितः मद्यपा स्त्रीषु रक्ताजे परनिन्दारताश्च जे पर स्त्री सेवका विप्रा परपै शून्य सूचका शूद्रान् भोजिनो जे च भार्या पुत्रांस् त्यजन्ति जे वेद निंदा पराजे च वेद शास्त्र निंदका तेखांग में पातकं मस्जं यदि नायापि ते गृहम् आदित्यं विष्णुमेशानंगनाध्यक्षं तु पार्वतीम् एतास्त्यक्त्वा गृहे मूढो जो अन्यं पूज्यते नरः तस्य पापेन लिप्यामि यदि नायापि ते गृहम् जोगाः स्पृशति पादेन उदिते अर्केन सुप्यसि एकाकी मिष्टमश्नान्ति तस्य पापं च जमाम्यहम् भर्तार अर्थहीनं च कुरूपं व्याधिपीडितं जान पूज्यते नारी तस्या पापस्य भागहम् अथ किं बहुनोक्तेन भो लुब्धक्तवाग्रत इति नायासि यदि नायासि ते गेहं मम सत्यं भवेति यत् तेन वाक्येन सन्तुष्टो व्याधो वै वित्तकल्मषः संहृत्य धनौ बाणं मृगो भोक्तो गृहं पति जलं पीत्वा तु हरिणः प्रविष्टो गहनं वनं गतौ सो तेन मार्गेण गतं येन मृगद्वयं लुब्धकेन तदा तत्र जालिमध्ये स्थितेन हि प्रत्युखे बिल्वपत्राणि त्रोटित्वा प्रतप्यं च शिवः शिवेति जल्पन् वै स्थितस्त्रैव जागृतः अदोदिते सुरबिम्बे आकामाजाग्रे कृते पापान् मुक्तो सद्यः शिवपूजा प्रभावतः जावद्निशो निरीक्षेत निराशो भोजनं प्रति ताभक्षुवृता चान्या मृगी तत्र समागता दृष्ट्वा मृगी तदा व्याघ्रो बाणौ धनुषि योजयेत् जावन्मुच्यन्तसौ बाणं तावत्तुक्तं तया तदा मां बाणं मुञ्च धर्मात्मं धर्ममां मुच्च सुव्रता अहं न बध्या सर्वे खामिति शास्त्रे विनिश्चितः राजानो मिथुनासक्तास्तनयो व्याधिपीडिता सहन्तव्यो मृगो राजा मृगी च शिशुनावृता अथवा धर्ममुत्सृज्य मां हनिष्यसि मानवः बालकं स्वगृहे मुक्त्वा सखिनां च निवेद वै सपदैरागमिष्यामि व्याध शृणु वचो मम चास्वभर्तार उत्सृज्य परपुंसि रता सदा तस्या पापेन लिप्यामि यदि नायामि ते गृहं मद्यं मांसं विषं दुग्धं नीलकुम्भफलानि च एतानि विक्रेदस्तु नरो मोहसमन्वितः तस्य पापेन लिप्यामि यदि नायापि ते गृहं तस्याः वचनं श्रुत्वा व्याधो विस्मयमागतः ततो व्याधेन सा मुक्ता गता वै निजमन्दिरं व्याधोऽपि तत् सरत्यक्त्वा जगाम स्वगृहं प्रति सर्वेखां वचनं ध्यायन् मृगाणां सत्यवादिनम् एतेखां घातको नित्यमहं गच्छामि कां गतिं दृष्ट्वा गृहं समायातो बालका क्षुधयावृता न अन्नं मांसं गृहे तस्य भोजनं येन जायते निरामिखं तु तं दृष्ट्वा निरासेत् भवंस्तथा व्याधोऽसि स्वतदा तत्र तेखां वाक्यां संस्मरन् न भोजनं न निद्रां च लभते विस्मयान्विता आगमिष्यन्ति ते नूनं तपदैरभिमन्त्रिता तोन्तानहं वदिष्यामि सतां व्रतमुत्तमं लुब्धकेन तदा भुक्तो हरिणः स्वपतैर्गतः स्वमाश्रमं तु सम्प्राप्तु यत् तदधरणीद्वयं सद्यः प्रसूता सा चैका द्वितीया रतिलालसा तृतीया विसमायाता बालकैर्बहुभिर्वृता सर्वाः समेताः एकत्र मरणे कृतनिश्चया परस्परं प्रजलपन्त्यो लुब्धकस्य विचेष्टितम् आयान्तं हरिणीं सूक्त्वा रूपाढ्यां रतिलला कृतिकृत्यो भवतत्र ताभ्यो वाक्यमताब्रवीत् जुष्माभिः संस्थेयं कर्तव्यं प्राणरक्षणं व्याघ्रादिभ्यो लुब्धकेभ्यो बालकानां प्रयत्नतः अहं मत्यानुगो भार्या न भुक्तं मोषमृतः प्रुणः स्वतु विज्ञेय तस्य जन्म निरर्थकं संतानात् स्वर्गमाप्नोति इह कीर्तिश्च शाश्वती सन्ततिर्जत्नतः पाल्या स्वर्गसौख्यप्रदायिका अपुत्रस्य गतिर्नास्ति इह लोके परत्र च केन केनाप्युपायेन पुत्र उत्पादयेत पुमान् मया च तत्र गन्तव्यं यत्र व्याधस्य मन्दिरं सत्यं तु पालनीयं स्यात् सत्यधर्मः प्रतिष्ठितः एतच्छ्रुत्वा तु ता नार्जो वाक्यमोचो सुदुःखिता वयं वाप्यविष्यामि त्वया सार्धं मृगोत्तमा तथा ते विप्रियं कान्त न स्मरामः कदाचन
पुष्पितेषु वनान्तेषु नदीनां संगमेषु च कन्दरेषु च शैलानां युष्माभिरक्षिता वयं न कार्य अद्यास्माकं विदितेन त्वया विना नारायणं पतिहीनानां जीवितैः किं प्रयोजनं मित्तं ददाति हि पिता मेतं भ्राता मेतं सुतः अमितस्य च दातारं भर्तारं का न पूजयेत् अपि द्रव्ययुक्ता नारी बहुपुत्र सुहृद्वृता सा शोच्या बन्धुवर्गस्य पतिहीना कुलाङ्गना गन्धमाल्ये स्त्रियो नित्यं प्रियन्ते भर्तुरग्रतः ना तंत्रा वाद्यते वीणा ना चक्रो भ्रमते रतः ना पति सुखमाप्नोति नारी पुत्र सतेर्वृता नास्ति भर्तृ समो धर्मो नास्ति धर्म समः सुहृत् नास्ति भर्तृ समो नाप्य स्त्रीणां भर्ता परागति एवं विरप्यता सर्वा मरणे कृतनिश्चया बालकैस्तैः समायुक्ता भर्तृशोकेन दुःखिता मृगस्तासां वचः श्रुत्वा हृदि चिन्ता पुरोभवत् गन्तव्यं किं न गन्तव्यं मया व्याधस्य मन्दिरम् एकदा सुकृतं रक्षन् कुटुम्बस्य क्षयो भवेत् तदन्तिकं न चेद्यामि मम सत्यं क्षयं व्रजेत् वरं पुत्रस्य मरणं भार्जायाः आत्मस्तथा सत्याकृतपरो नित्यम् आकल्पं रौरवं व्रजेत् तस्मात् सत्यं पालनीयं नरे श्रेयो अर्थभिः सदा एवं संचित्य हरिणो धर्मान् हृदि मनोहरं ताभिः सहैव च शनैः क्षणास्ताश्रामं ययौ तस्मिन् सुरसि स्नात्वा कर्मण्यासं चकारः तल्लिङ्गं प्रणिपत्यासु हृदि ध्यायन् सदाशिवं पानं मानं परित्यज्य मैथुनं भोगमेव च कामं क्रोधं तथा लोभं मायां मोक्षविनाशिनं बन्धित्वा तु ते तु तं देवं लुब्धकाभिमुखं ययौ तस्य भार्याश्च पुत्राश्च मरणे कृतनिश्चया अनासकं व्रतं गुह्य पृष्ठलग्ना समाययो भार्या पुत्रै परिवृतो मृकस्तं देशमागतः क्षुदितै बालकैर्युक्तो लुब्धको यत्र तिष्ठति अथ तं देशमागत्य कुटुम्बेन समन्वितः पालायान् सत्यवाक्यानि लुब्धकं वाक्यं ब्रवीत् मृगवाच जाहि मां प्रथमं व्याध पश्चादेताक्रमेण तु बालका मे तथा पश्चात् हन्यतां मा विलम्बय लुब्धकेस्तु मृगा भक्ष्य नास्ति दोषः कदाचन वयं जास्यामः स्वर्गलोकं सत्यपूता न संशया कथा ते सुकुटुम्बस्य प्राणयात्रा भविष्यति एतत् श्रुत्वा तु वचनं मृगेण परिभाषितम् आत्मानं निन्दित्वा तु लुब्धको वाक्यं ब्रवीत् लुब्धकवाच अहो मृगमहासत्त्व गच्छ गच्छ स्वमाश्रमम् आमिखेन नाहंकारजं यद्भाव्यं तद्भविष्यति जीवानां घातनं पापे बन्धने तर्जने तथा न मे पापं करिष्यामि कुटुमार्थे कदाचन त्वं गुरुर्मम धर्माणाम् उपदेष्टा मृगोत्तम गच्छ गच्छ मृगश्रेष्ठ कुटुम्बेन समन्विता मया त्यक्तानि शस्त्राणि सतधर्मः समाश्रितः मृगवाच कर्मण्यासमहं कृत्वा त्वत्साकाशमिहागतः हन्यतां शीघ्रं न ते पापं भविष्यति मया दत्ता पुरा वाचा तया बद्धो न जाम्यहम् इत्युक्त्वा तु वचनं लुब्धको वाक्यं ब्रवीत् लुब्धकवाच त्वं बन्धुस्त्वं गुरुस्त्राता त्वं मे माता पिता सुहृत् मया त्यक्तानि शस्त्राणि त्यक्तं मायादिकं बलं कस्य भार्या सुता कस्य कुटुम्बश्च महामृग तैः स कर्म भोक्तव्यं मृग गच्छता सुगम इत्युक्त्वा च सदा तूर्णं बभं च सासरं धनु मृगं प्रदक्षिणीकृत्य नमस्कृत्य समापयेत् एतस्मिन् तरेर्नेनुर्देवदुद्धुवयो दिवि आकाशात् पुष्पवृष्टस्तु पपात्सु मनोहरा तदा दूता समायातो विमानं गृहे शोभनं देवदूतवाच अहो व्याध महासत्त्व सर्वदत्त्व क्षयङ्करः विमानादि आरुह्य स्वदेहं स्वर्गमामिष चतुर्दश्या प्रभावेन पातकं ते क्षयङ्गतम् उपवासस्तु संजातो निशिजागरणं कृतं जामे जामे कृता पूजा अज्ञानेन शिवस्य च सर्वपाप विनिर्मुक्तो गच्छ त्वं भद मंदिरम विमानं च समारुह्य सच्या चित्रपदं व्रज मृगराज महासत्व भार्या पुत्र समन्वितः भार्यात्री तय संयुक्तो नक्षत्र पदमाप्नहि तब नामना तु नक्षत्रं लोके ख्यातं भविष्यति
एतच्छ्रुत्वा तु वचनं लुब्धकेन समन्वितं विमानं तु उत्तरातराहुष नक्षत्रपादमागतः हरिणीद्वै मन्वेनं पृष्ठतो मृगमेव च तारात्रितय संयुक्तं मृगशीर्षं तदुच्यते बालकं द्वितीयं चाग्रे तृतीया पृष्ठतो मृगो पृष्ठस्तस्य सम्प्राप्त मृगशीरस्य छन्निधौ ऋक्षराड दृश्यते अद्यापि ऋक्षं व्योम्नि हनुत्तमम् उपवासं करिष्यन्ति जाग्रेण समन्वितं यथोक्त शास्त्रमार्गेण तेषां मोक्षो न संशयः चतुर्दशी समं नास्ति व्रतं पापक्षयावहम् यत्कृत्वा सर्वपापेभ्यो मुच्यते नात्र संशयः अश्वमेध सहस्राणि वाजपेय शतानि च प्राप्नोति तत्फलं सर्वं नात्र कार्या विचारणा। ओम जय जय श्री लिंग पुराणोक्त नारक निवारण चतुर्दशी व्रत कथा संपूर्णम्।